من مكتبه الكفا أتدك حتى جانبهم قلنا إليه لهم تروم يكو بيت كبويم व्यग्रामदे सजनन जने अभि तस्मात् विराट जायत विराजो अशिपूर्णः सजातो अध्यरिष्चदा पश्चात् भूमिमदो पुरः यत्पुरुषेण हविषाः देवा यज्ञवधन्वदा वसन्तो अस्याशीताच्यम् ग्रीष्मयित्म शरत्तमि सप्तास्यासंपरितयः त्रिसप्तसमिधकृताः देवाय यज्ञम् तन्वाराः अबध्नन् पुरुषम् भसम् तैयज्ञम् बर्हिः प्रोक्षन् पुरुषम् जातमकृतः तेन देवा अयजन्ता साध्यारुषयश्च ये तस्मादेज्ञात् सर्वभूतः सम्भृतम् पृषदाज्ञम् पशुगस्ताग्रे वायव्यारे आरण्यान्धाः तस्मादेज्ञात् सर्वभूतः रक्षस्य मामि तज्ञे सम्भारुं त्रिलङ्गे।